सहस्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च तदन्वले च नमो गीताय च शिपिविष्टाय च नमो मीदुष्टमाय ओम नमः शिवाय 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 सतजन्मने च नमो गीताय च शिपिविष्टाय च नमो मीदुष्टमाय शेषुमते च नमो हस्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च संवृत्वने च नमो अद्वियाय च प्रथमाय च नमः राजवे च गिराय च नमः दिव्याय च दिव्याय च नमः पूर्वमध्याय च पूर्वमध्याय च नमः स्रोतस्याय च दिव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जगन्याय च पुण्याय च नमः सोभ्याय च प्रतिशर्याय च नमो याम्याय च क्षेम्याय च नमः पूर्वर्याय च कल्याय च नमः सोभ्याय च वसन्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिशवाय च नमः आशुषेणाय च शाशुरथाय च शाशुरथाय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिशवाय च नमः आशुषेणाय शाशुरथाय च नमः चोराय च विन्दते च नमो वन्दिने च वरूधिने च नमो किन्दिने च कवचिने च नमः श्रोताय च सुमशीलाय च नमः नमो तुन्तुभ्याय च हनन्याय च नमो तुष्णवे च प्रमुञ्चाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च चुष्मते च नमस्ते क्षणवे च आयुधिने च नमः स्वायुधाय च नमः सुधन्वने च नमः सूर्याय च पद्याय च नमः काट्याय च दीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैसन्ताय च नमः कूप्याय च वट्याय च नमो वश्याय च वद्युत्याय च नमः पूर्ण्याय च तस्याय च नमो वात्याय च जेष्ठ्याय च नमो वास्तव्याय च वास्तुपाय च ओम हर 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 ओम नमः सोमाय च रुद्राय च नमः साम्राय च चारुणाय च नमः शंखाय च पशुपतये च नमः उग्राय च भीमाय च नमो आग्नेवदाय च दूरेवदाय च नमो हन्त्रे च हनीयसे च नमो पुक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः नमः शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थाय च कूर्याय च नमः पाद्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आसाद्याय च दाद्याय च नमः शस्याय च प्रेम्याय च नमः शिखत्याय च प्रवाक्याय च शयनाय च नमः कपर्दिने च पुनस्तये च नमो घोष्याय च जुह्याय च